EPG पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। अहं दीपेश विनोद कतिरा श्री सोमनाथ संस्कृत विश्वविद्यालये व्याकरणविभागे सहायक आचार्यः। अद्य अस्मिन् वैयाकरणसिद्धान्तकौमुदी नामके ग्रन्थे ये पाठाः कल्प्यमानाः सन्ति तत्र सप्तमे पाठे भवतां सर्वेषां स्वागतं विदधामि। अस्यां शृङ्खलायाम् आदिमपञ्चपाठेषु संज्ञासूत्राणि चर्चाधीनानि आसन्। ततः परं विगते पाठे कतिपयपरिभाषासूत्राणि अस्माभिः चर्चितानि। तमेव क्रमम् अनुसरन्तः पुनरपि कानिचन परिभाषासूत्राणि अस्मिन् पाठे चर्चयिष्यामः। परिभाषा रूपाणि सूत्राणि पाणिनीयव्याकरणे उपलभ्यन्ते एव। तानि तु अत्र चर्चितानि एव, किन्तु पाणिनीयव्याकरणम् आश्रित्य भगवता पतञ्जलिना यत् व्याकरणमहाभाष्यं विरचितं तत्रापि कतिचन परिभाषारूपाणि वाक्यानि व्याकरणप्रक्रियायाम् अत्यन्तम् उपकुर्वन्ति। तादृशानां वाक्यानां तत्रापि चितानाम् अत्यन्तमहत्त्वपूर्णानां वाक्यानां सङ्ग्रहः अपि अत्र प्रस्तूयते। सम्प्रति तस्मात् इति उत्तरस्य इति अपरा तत्सदृशी एव परिभाषा चर्च्यते। व्यवहिताव्यवहितयोः पूर्वापरयोश्च कार्यप्राप्ते अव्यवहितस्य परस्य च स्थाने एव कार्यं भवेत् इति नियमयति तस्मादित्युत्तरस्य इति परिभाषा। अत्र तस्मादिति पञ्चम्येकवचनान्तं पदम्, इति अव्ययम्, एवञ्च उत्तरस्य इति षष्ठ्येकवचनान्तं पदं भवति। तस्मादिति इत्यत्र सन्धिविच्छेदः प्रदर्श्यते। तस्मात् इति इत्येवं झलाञ्जषोन्ते इति सूत्रेण अत्र सन्धिः कृतो वर्तते। एवञ्च इति उत्तरस्य इत्युत्तरस्य एवम् इको यणचि इति सूत्रबलेन अत्र सन्धिः वर्तते। अनुवृत्त्या तस्मिन्निति निर्दिष्टे पूर्वस्य इति पूर्वसूत्रात् निर्दिष्टे इति पदं लभ्यते। निर्दिष्टे इति सप्तम्यन्तपदस्य निर्दिष्टात् इत्येवं पञ्चम्यन्तपदे विभक्तिविपरिणामः कर्तव्यो भवति। पञ्चम्यन्तपदार्थानां व्यवधानरहितम् उच्चारणं तदा एव भवति यदा पञ्चम्यन्तपदार्थापेक्षया व्यवधानरहितस्य उत्तरस्य कार्यं भवति। अतः स्पष्टमस्ति यत् प्रकृतपरिभाषासूत्रस्य सहायतया विधिसूत्रेषु स्थितानां पञ्चम्यन्तपदानाम् अर्थेभ्यः अव्यवहितस्य परस्य स्थाने कार्यं भवति, न तु पूर्वस्य, नैव व्यवहितपरस्य स्थाने। मूले वृत्तिरुच्यते पञ्चमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम्। पञ्चमी निर्देशेन इत्यस्य अर्थः भवति पञ्चम्यन्तपदानाम् उदः इत्यादीनाम् अर्थानां व्यवधानरहिते उच्चारिते सति क्रियमाणं विधीयमानं कार्यं पञ्चम्यन्तपदार्थेभ्यः व्यवहितस्य व्यवधानरहितस्य परस्य स्थाने स्यात्। पञ्चम्यन्तपदं येन सूत्रेण कार्यं करणीयं स्यात् तस्मिन् सूत्रे अन्वेषणीयं भवति। यथा उदस्थास्तम्भोः पूर्वस्य इत्यादि सूत्रेषु स्थितानि पञ्चम्यन्तपदानि उदः इत्यादीनि सन्ति। पञ्चम्यन्तपदस्य अर्थः प्रयोगे अन्वेषणीयः भवति। यथा पञ्चम्यन्तपदस्य उदः इत्यस्य अर्थः उद् अधिकं स्थानम् उद् स्तम्भनम् इत्यत्र स्थितः उद् इति वर्तते। उदाह्रियते तस्मादित्युत्तरस्य परिभाषायाः सहायेन उदस्थास्तम्भोः पूर्वस्य इति सूत्रस्य अर्थो भवति उद् इत्यस्माद् अव्यवहितपरयोः स्थास्तम्भोः पूर्वसवर्णः स्यात्। यथा उत्थानम् उत्तम्भनम्। अत्र उद् स्थानम् उत्तम्भनम् इति स्थितौ उदस्थास्तम्भोः पूर्वस्य इति सूत्रेण उद् इत्यस्माद् अव्यवहितपरयोः स्थास्तम्भोः स्थाने प्राप्तः पूर्वसवर्णः आदेः परस्य इति परिभाषाबलेन
आदेः सकारस्य स्थाने प्राप्नोति। उद् परस्थानम् अत्र उदः परस्य स्था इति धातुः अत्र उदः परः स्था इति धातुः स्थितः वर्तते, किन्तु उभयोः मध्ये प्र इत्यस्य व्यवधानं विद्यते। अतः अत्र उदस्थास्तम्भोः पूर्वस्य इति सूत्रेण जायमानः पूर्वसवर्णः आदेशः न भवति। तस्मादित्युत्तरस्य इति परिभाषा सूत्रस्य कारणात् तिङतिङः सूत्रस्य ईडे अग्निं प्रयोगे प्रसक्तिर्न विद्यते, यतः अग्निम् इति अतिङन्तपदात् ईडे इति तिङन्तं पदं परे स्थितं नास्ति, अपि तु पूर्वे विद्यमानम् अस्ति। तिङतिङः अतिङन्तात् परं सम्पूर्णं तिङन्तं पदं निघातः अर्थात् अनुदात्तस्वरयुक्तः भवति इति अर्थकं सूत्रं वर्तते। इदानीम् अलोन्त्यस्य इति अपरं परिभाषासूत्रं चर्चयामः। अन्त्यस्य अलः नाम वर्णस्य स्थाने कार्यं कर्तुं नियमयति एतत् सूत्रम्। अत्र अलः इति षष्ठ्येकवचनान्तं पदं वर्तते, अन्त्यस्य इत्यपि षष्ठ्येकवचनान्तं पदं वर्तते। अलोन्त्यस्य इत्यत्र अलस् अन्त्यस्य इत्येवं सन्धिविच्छेदः प्रदर्शयितुं शक्यः। एवञ्च तदनन्तरं सकारस्य स्थाने ऋत्वं पुनश्च रोः स्थाने उकारः एवञ्च अकार उकारयोः सन्धौ कृतायाम् अलो इति पदं सिद्ध्यति। अनुवृत्त्या षष्ठीस्थाने योगः इति सूत्रात् षष्ठी तथा च स्थाने इति पदद्वयम् उपलभ्यते। तत्र षष्ठीस्थाने योगः सूत्रात् अनुवृत्तस्य षष्ठी इति प्रथमान्तस्य पदस्य षष्ठ्या इति एवं तृतीयान्तपदे विपरिणामः कर्तव्यो भवति। एवञ्च प्रकृतसूत्रे अलोन्त्यस्य इत्यत्र विधीयमानः आदेशः तथा निर्दिष्टस्य इति पदत्रयम् अध्याहर्तव्यं भवति। तत्र वृत्तिरुच्यते षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्थाने आदेशः स्यात् इति। षष्ठीनिर्दिष्टस्य नाम षष्ठीविभक्त्या निर्दिष्टम् उच्चारितं संयोगान्तस्य लोपः इति ईदृशसूत्रेषु स्थितं षष्ठ्यन्तं पदं संयोगान्तस्य प्रभृति पदार्थानां स्थाने जायमान आदेशः अन्त्यस्य अन्तिमस्य अलः नाम अल्वर्णस्य स्थाने भवति। यद्यपि अलोन्त्यस्य सूत्रे निर्दिष्टस्य इति पदम् अध्याह्रियते, तथापि उदाहरणेषु निर्दिष्टस्य नाम उच्चारितस्य अर्थः गृह्यते। उदाहरणानां लौकिकत्वात् लोके अर्थस्य प्रधानत्वाच्च। उदाहरणानि: य आदेशः षष्ठीविभक्त्या निर्दिष्टस्य तन्नाम उच्चारितस्य अर्थस्य स्थाने प्राप्नोति, सः आदेशः तस्मिन् उच्चारितार्थे यः अन्तिमः अल् वर्तते तस्य स्थाने विधीयते। यथा त्यदादीनामः इति सूत्रे त्यद् आदि शब्दानाम् अ आदेशः भवति। अत्र षष्ठीस्थाने योगः इति परिभाषासूत्रस्य सहायतया सम्पूर्ण त्यदादीनां स्थाने अ आदेशः प्राप्नोति। परम् अलोन्त्यस्य परिभाषासूत्रस्य सहायतया त्यदादिषु अन्त्य अलां द आदीनां स्थाने एव अ आदेशो भवति। अत्र सूत्रे त्यदादीनां पदमिदं षष्ठीविभक्त्या निर्दिष्टं वर्तते। सुध्युपास्यः इति उदाहरणे सु द ध य उपास्यः इति दशायाम् अलोन्त्यस्य परिभाषासूत्रस्य सहायतया संयोगान्तस्य लोपः इति सूत्रेण संयोगान्तपदे सु द ध य इत्यत्र अन्त्यस्य अलः यकारस्य लोपः प्राप्नोति। अलोन्त्यस्य सूत्रे आदेशः इति अध्याहारात् आर्धधातुकस्येड्वलादेः इति सूत्रेण वलादेरार्धधातुकस्य विहितः इट् आगमः भविता इत्यादिषु उदाहरणेषु भू तृ इत्यवस्थायां वलादेरार्धधातुकस्य तृ इत्यस्य ऋकारात् पूर्वो न भवति इति प्रत्युदाहरणम्। पुनश्च अलोन्त्यस्य सूत्रे अलः ग्रहणात् वसुस्रंसु ध्वंस्वनडुहान्दः इति सूत्रे पदस्य इत्यधिकृत्य अनडुहान्तस्य पदस्य अनेन विहितः द आदेशः परमानडुद्भ्याम् इत्यत्र अन्त्यस्य सम्पूर्णस्य अनडुद् पदस्य न भवति। इदानीं ङिच् इति अपरं परिभाषासूत्रं वर्तते। ङित् आदेशः अन्त्यस्य अलः स्थाने कर्तुं व्यवस्थापयति इदं सूत्रम्। अत्र ङित् इति प्रथमैकवचनान्तं पदं च इति
अव्ययं वर्तते। सन्धिविच्छेदः ङित् च। अत्र स्तोश्चुनाश्चुः इति सूत्रेण तकारस्य स्थाने चकारः विधीयते। समासविग्रहस्तावत् ङ इद्यस्य सः ङित् इत्येवं बहुव्रीहि समासत्वेन क्रियते। षष्ठीस्थाने योगा इत्यतः षष्ठी, अलोन्त्यस्य इत्यतः समग्रमपि सूत्रम् अनुवृत्त्या अस्मिन् सूत्रे प्राप्यते। तथा च वृत्तिः उच्यते अयमपि अन्त्यस्य एव स्यात् सर्वस्य इत्यस्य अपवादः। अनेकाल्शित् सर्वस्य इति सूत्रेण यः सर्वादेशः उच्यते तस्य अयम् अपवादः भवति इति तात्पर्यम्। ङित् तन्नाम ङ इत्यस्य तादृशः आदेशः अनेकाल् सन्नपि अन्त्यस्य अलः अल्वर्णस्य स्थाने भवति इति तात्पर्यम्। सर्वस्य इति अस्य अपवादः। प्रकृतसूत्रम् अनेकाल्शित् सर्वस्य इति परिभाषासूत्रस्य अपवादसूत्रमस्ति। अपोद्यते बाध्यते अनेन इति अपवादः। बाहुलकः करणे घञ् येन नाप्राप्ते अवश्यप्राप्ते यो विधिः आरभ्यते स तस्य अपवादः इति अपवादलक्षणम् उक्तम्। अप्राप्ते इति भावे क्तः येन इति कर्तरि तृतीया द्वौ नयौ आवश्यकत्वं बोधयतः। यत् कर्तृकावश्यकप्राप्तौ सत्यां यो विधिः आरभ्यते स आरभ्यमाणविधिः तस्य अवश्यप्राप्तस्य अपवादबोधकः भवति इति अपवादलक्षणस्य अर्थः। अयञ्च न्यायसिद्धः। अवाङ्गादयो हि ङित आदेशाः सर्वे अनेकालः एव। अतः समेषां ङिताम् अवङ्गादि आदेशानाम् अनेकाल्त्वात् सर्वत्र ङिच्च परिभाषासूत्रस्य विषये अनेकाल्शित् सर्वस्य इति परिभाषासूत्रस्य अवश्यप्राप्तित्वेन ङिच्च परिभाषासूत्रस्य व्यर्थत्वात् अनेकाल्शित् सर्वस्य सूत्रस्य ङिच्च परिभाषासूत्रमिदम् अपवादसूत्रमस्ति। अतः यस्मिन्नादेशे ङकारस्य इत्संज्ञा भवति सः आदेशः अनेकाल् सन्नपि सम्पूर्णस्य स्थानिनः न भवति। प्रत्युत प्रकृतसूत्रस्य सहायतया स्थानिनि यः अन्त्यः अल् तस्य स्थाने एव आदेशः भवति। तत्र उदाह्रियते गवाग्रम् इति। अत्र गो अग्रम् इत्यवस्थायाम् अनेकाल् षित् सर्वस्य इति परिभाषासूत्रस्य सहायेन अवङ्स्फोटायनस्य इति सूत्रेण अनेकाल् अवङ् आदेशः सम्पूर्णस्य गोशब्दस्य स्थाने प्राप्तो भवति। किन्तु अनेकाल्शित् सर्वस्य इति परिभाषासूत्रं प्रबाध्य ङिच्च इति परिभाषासूत्रस्य सहायतया ङित् अवङ् एङन्ते गोपदे पदान्तस्य गकारोत्तरवर्तिनः अन्त्यस्य अलः ओकारस्य स्थाने भवति। अत्र शङ्का भवति अलोन्त्यस्य इति परिभाषासूत्रस्य सहायतया एव ङितः अवङ्गादि आदेशाः तत्तद् विधायकसूत्रेण अन्त्यस्य अलः स्थाने भवितुं शक्नुवन्ति। तर्हि ङिच्च इति परिभाषासूत्रस्य का आवश्यकता? तत्र उच्यते अवङ्गादयः हि सर्वे ङितः आदेशाः अनेकाल् एव। अतः ङिच्च इति परिभाषासूत्राभावे अवङ्गादि आदेशानाम् अनेकाल्त्वात् अलोन्त्यस्य इति परिभाषासूत्रं प्रबाध्य अनेकाल्शित् सर्वस्य इति परिभाषासूत्रस्य सहायेन तत्तद् विधायकसूत्रद्वारा सर्वत्र ङिदादेशेषु सम्पूर्णस्य षष्ठीनिर्दिष्टस्य स्थाने ङिदादेशस्य प्राप्तित्वात् अन्त्यस्य अलः स्थाने ङिदादेशविधानाय ङिच्च इति परिभाषासूत्रम् आवश्यकं वर्तते। इत्थं ङिच्च इति सूत्रस्य चर्चा अत्र समाप्ता। इदानीं मूले आदेः परस्य इति अपरा परिभाषा चर्चिता वर्तते। पञ्चम्यन्तात् परस्य आदेः स्थाने कार्यं भवेत् इति व्यवस्थापयति एतत् सूत्रम्। आदेः इति षष्ठ्यैकवचनान्तं पदं, परस्य इत्यपि षष्ठ्येकवचनान्तं पदम्। अलोन्त्यस्य इति सूत्रात् अलः इति अनुवर्तते। एवञ्च षष्ठीस्थाने योगा इति सूत्रात् षष्ठी इति अनुवर्तते। एवञ्च मूले वृत्तौ उक्तं परस्य यद्विहितं तत् तस्य आदेः बोध्यम् अलोन्त्यस्य इत्यस्य अपवादः। तन्नाम परस्य स्थाने विधीयमानं तन्नाम क्रियमाणं कार्यं परस्य आदिवर्णस्य स्थाने भवेत्। उदाह्रियते उत्थानम् उत्तम्भनम् इत्यनयोः प्रयोगयोः उद् स्थानं तथा च उद् स्तम्भनम् इति स्थितौ आदेः परस्य इति परिभाषासूत्रस्य सहायतया
उदस्थास्तम्भोः पूर्वस्य इति सूत्रेण स्थास्तम्भोः आदिसकारस्य स्थाने पूर्वदकारस्य सवर्णः थकारः आदेशो भवति। तत्र शङ्का उत्पद्यते, उद् स्थानं तथा उद् स्तम्भनम् इति स्थितौ स्थास्तम्भोः सकारस्य स्थाने पूर्वदकारस्य कः सवर्णः आदेशः भवति? यतोहि दकारस्य कोऽपि एकः सवर्णः नास्ति, अपि तु पञ्चसवर्णाः सन्ति, त थ द ध न इत्येते। अस्याः शङ्कायाः समाधानाय स्थानेन्तरतमः इति परिभाषासूत्रस्य सहायता गृह्यते। तथा अस्याः सहायतया प्राप्तादेशेषु सदृशतमः निकटतमः आदेशः क्रियते। सादृश्यञ्च उच्चारणस्थानानि आभ्यन्तरयत्नान् बाह्ययत्नान् च आधारीकृत्य दृश्यते। अतः सर्वप्रथमम् उच्चारणस्थानविषये विचारानन्तरं स्पष्टं भवति यत् लुतुलसानां दन्ताः इत्यनुसारं सकारेण सह तवर्गीयानां समेषां वर्णानां स्थानकृतसादृश्यस्य सद्भावात् कस्यापि एकस्य तवर्गीयस्य सकारेण सह स्थानकृतसादृश्यं नास्ति। अनन्तरं यत्नेषु प्रथमं तावत् आभ्यन्तरयत्नोपरि दृष्टिः पात्यते। तेन ज्ञायते यत् ईषद्विवृतमूष्मणाम् इत्यनुसारम् अथवा विवृतमूष्मणाम् इत्यपि चिन्तयामश्चेत् सकारस्य आभ्यन्तरः यत्नः विवृतः भवति। अत्र दकारसवर्णाः भवन्ति, तेषां तु स्पृष्टो यत्नः विद्यते। स्पृष्टं प्रयत्नं स्पर्शाणाम् इति उक्तत्वात्। एवञ्च तथ दधन इत्येतेषां वर्णानां स्पृष्टम्, अतः आभ्यन्तरयत्नानुसारमपि सकारेण सह कस्यापि एकस्य तवर्गीयवर्णस्य सादृश्यं नास्ति। तदा बाह्ययत्नान् अधिकृत्य वयम् आन्तरतम्यपरीक्षां कुर्मः। तथा कृते सति ज्ञायते यद् विवार श्वास अघोष महाप्राणवतः सकारस्य तादृशः एव विवार श्वास अघोष महाप्राणवान् थकारः एव अन्तरतमः भवति। एवञ्च सकारस्य स्थाने थकारः आदेशः क्रियते। अतः आदेः परस्य इति परिभाषासूत्रस्य सहायतया स्थास्तम्भोः सकारस्य स्थाने पूर्वसवर्णः थकारः कर्तुं शक्यः। सम्प्रति अनेकाल्शित् सर्वस्य इति परिभाषां चिन्तयामः। सम्पूर्णस्य स्थानिनः आदेशो भवेद् इति व्यवस्थां कर्तुं भगवता पाणिनिना एषा परिभाषा सूत्रिता वर्तते। तत्र अनेकाल् षित् सर्वस्य इत्येवं पदत्रयं वर्तते। तत्र अनेकाल् इति प्रथमैकवचनान्तं पदं, षित् इति अपि प्रथमैकवचनान्तं पदम्, अथवा अनेकाल् षित् इति समग्रमपि प्रथमैकवचनान्तं पदं ग्रहीतुं शक्यते। एवञ्च सर्वस्य इति षष्ठ्येकवचनान्तं पदं भवति। न एकः अनेकः, अत्र नये तत्पुरुषसमासो वर्तते। एवञ्च अनेकः अल् यस्य सः अनेकाल्, एवं बहुव्रीहिसमासः क्रियते। शकारः इद् यस्य सः षित् इत्येवं बहुव्रीहिसमासः। एवञ्च अनेकाल् च षित् च इति अनेकाल् षित्, एवं बहुव्रीहिगर्भसमाहारद्वन्द्वसमासः सिद्ध्यति। अत्र षष्ठीस्थाने योगः इति सूत्रात् अनुवृत्त्या षष्ठी इति पदं समुपलभ्यते। यस्मिन् आदेशे अनेके अलः वर्णाः स्युः तथा यस्य श इत्संज्ञकः स्यात् सः आदेशः सम्पूर्णस्थानिनः भवति। उदाह्रियते अनेकालः एकाधिकवर्णवतः आदेशस्य उदाहरणमस्ति रामैः इति। अत्र रामभिस् इत्यवस्थायाम् अनेकाल्चित् सर्वस्य इति परिभाषासूत्रस्य साहाय्येन अतोभिस ऐस् इति सूत्रेण सम्पूर्णस्य भिसः स्थाने अनेकाल् ऐस् आदेशः भवति। ऐस् इत्यत्र अल् द्वयं, तन्नाम वर्णद्वयम् ऐकारः सकारश्च वर्तते। अतः अयम् आदेशः अनेकाल् वर्तते। प्रकृतसूत्रम् अलोन्त्यस्य इति सूत्रस्य अपवादः वर्तते। तत्र प्रश्नो भवति, रामैः इत्यत्र रामभिस् इत्यवस्थायाम् अलोन्त्यस्य परिभाषासूत्रस्य सहायतया अतोभिस ऐस् इति सूत्रेण भिस् इत्यत्र अन्त्य अलः सकारस्य स्थाने ऐस् आदेशः कथं न भवति? तत्र उच्यते अनेकाल्शित् सर्वस्य इति सूत्रमिदम् अलोन्त्यस्य इति सूत्रस्य अपवादः अस्ति। तस्मात् अलोन्त्यस्य इति सूत्रं प्रबाध्य
अनेकाल्शित् सर्वस्य इति परिभाषासूत्रस्य सहायतया अतो भिस ऐस् इति सूत्रेण सम्पूर्णस्य भिसः स्थाने अनेकाल् ऐस् आदेशः कर्तव्यो भवति। अष्टाभ्यः औष् इत्यादि स्थलेषु आदेः परस्य इति सूत्रस्यापि परत्वाद् अनेकाल् षित् सर्वस्य इति सूत्रमिदम् अपवादसूत्रं भवति। अष्टौ अष्टौ इत्येवं प्रथमा बहुवचनम् एवं द्वितीया बहुवचनं रूपं भवति। तत्र अष्टञ्जस् अथवा अष्टंशस् इति स्थितौ अनुबन्धलोपे अष्टन आविभक्तौ इति सूत्रेण आत्वे कृते कृताकाराद् अष्टा शब्दात् परयोर्जश्शसोर् विधीयमानः औष् आदेशः अलोन्त्यस्य सूत्रं बाधित्वा आदेः परस्य इति सूत्रस्य सहायतया अस् इत्यत्र आदेः अकारस्य स्थाने प्राप्तो भवति। किन्तु आदेः परस्य इति सूत्रमपि परत्वाद् अनेकाल्शित् सर्वस्य इति सूत्रं बाधते। अन्ततः अनेकाल्शित् सर्वस्य इति परिभाषासूत्रस्य सहायतया अष्टाभ्यः औष् इति सूत्रेण सम्पूर्णस्य अस् भागस्य स्थाने अनेकाल् औष् आदेशः, यद्यपि अनेकाल् नास्ति किन्तु षित् भूतः अयम् औष् आदेशः विधीयते। षित् आदेशस्य उदाहरणम् अन्यदपि इतः इत्यस्मिन् प्रयोगे इदं तस् तसिल् इति दशायां सम्पूर्णस्य इदं शब्दस्य स्थाने इदम इष् इति सूत्रेण इष् आदेशो भवति। इष् आदेशे अन्त्यशकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा कारणात् अयम् आदेशः षिद् वर्तते। अतः प्रकृतसूत्रस्य सहायतया सम्पूर्णस्य इदं शब्दस्य स्थाने इष् आदेशो निर्बाधरूपेण भवति। परन्तु यदि प्रकृतसूत्रे षिद्ग्रहणं न स्यात् तर्हि अलोन्त्यस्य परिभाषासूत्रस्य सहायतया इदं शब्दस्य अन्त्य अलः मकारस्य स्थाने इष् आदेशो भूत्वा अनिष्टप्रयोगः सिद्धः भविष्यति। अतः एवं न स्यात्, तस्मात् प्रकृतसूत्रे षिद्ग्रहणम् आवश्यकं भवति। पुनश्च शङ्का जायते, इष् इत्यादयः यावन्तः अपि षितः आदेशाः सन्ति ते सर्वे अनेकालः एव सन्ति खलु। अतः अनेकाल्त्वादेव ते सर्वे आदेशाः समग्रस्य स्थानिनः भवितुम् अर्हन्ति एव। तर्हि पृथग् रूपेण अनेकाल्शित् सर्वस्य इति सूत्रे षिद्ग्रहणस्य का अपेक्षा वर्तते? तत्र समाधानं क्रियते। अनेकाल्शित् सर्वस्य इति सूत्रे षिद्ग्रहणद्वारा आचार्यः ज्ञापयति नानुबन्धकृतम् अनेकाल्त्वम् इति। अर्थात् अनुबन्धान् आधारीकृत्य कमपि आदेशम् अनेकालं मन्तुं न शक्नुमः यावत् अनुबन्धातिरिक्ताः अन्ये अलः अनेकेन स्युः तावत्। यथा इष् आदेशे शका श इत्यस्य इत्संज्ञायां सत्यां केवलम् इ शेषः तिष्ठति। अतः अयम् आदेशः अनेकाल् भवितुं न शक्नोति। तस्मात् अयम् आदेशः सम्पूर्णस्य स्थानिनः भवितुं न अर्हति। एतादृशेषु स्थलेषु अनेकाल्शित् सर्वस्य सूत्रस्य प्रसक्तिः स्यात् तथा च सम्पूर्णस्य स्थानिनः षिद् आदेशः स्यात्। एतदर्थं प्रकृतसूत्रे षित् इति एतस्य अंशस्य ग्रहणं कृतं वर्तते। सम्प्रति अपरां परिभाषां चिन्तयामः। स्वरितेनाधिकारः इति परिभाषा वर्तते। कस्य पदस्य अधिकारः उत्तरसूत्रे अनुवृत्तिः करणीया इति नियन्तुम् एतत् सूत्रं प्रवर्तितं वर्तते। अत्र स्वरितेन इति तृतीया एकवचनान्तं रूपं वर्तते। एवञ्च अधिकारशब्दः प्रथमैकवचनान्तं रूपं वर्तते। स्वरितेन इत्यत्र इत्थम्भूतलक्षणे इति सूत्रेण तृतीया विभक्तिः विद्यते। क्रमशः स्वरितत्वधर्मेण युक्तस्य पदस्य अधिकारः अनुवृत्तिरूपव्यापारः अग्रिमेषु सूत्रेषु कर्तव्यो भवति। उदाहरणं प्रत्ययः, परश्च, धातोः, अङ्गस्य इत्यादीनि स्वरितचिह्नविशिष्टानि अधिकारसूत्राणि ततः परवर्तिषु सूत्रेषु अनुवृत्त्या लब्धव्यानि भवन्ति। आधुनिककाले संस्कृतव्याकरणग्रन्थेषु अनुनासिकचिह्नं यथा नोपलभ्यते तथैव स्वरितस्यापि चिह्नं नोपलभ्यते। अत्र स्वरितेनाधिकारः इत्यस्य वृत्तौ काश्चन
अन्याः अपि परिभाषाः विमृष्टाः सन्ति दीक्षितेन। एताः परिभाषाः सूत्ररूपेण पाणिनिना साक्षात् यद्यपि पठिताः न सन्ति तथापि भाष्यादिषु उपलभ्यन्ते। अतः अमीषामपि अध्ययनम् अपेक्षितं भवति। तत्र परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषा वर्तते। उत्तरोत्तरम् इत्यत्र आनुपूर्वे द्वे वाच्ये इति वार्तिकेन द्वित्वं। बलवत् शब्दात् द्विवचन विभज्योपपदे तरवीयसुनौ इति सूत्रेण ईयसुन् प्रत्ययकृते विन्मतोर् लुक् इति सूत्रेण मतुपो लुकि बलीयस् इति शब्दः सिद्ध्यति। पर नित्य अंतरंग अपवाद सूत्रेषु पूर्वसूत्रापेक्षया उत्तर सूत्रं बलवद् भवति। अर्थात् परसूत्रापेक्षया नित्यान्तरंगापवाद सूत्राणि बलीयांसी भवन्ति। नित्यसूत्रापेक्षया अंतरंगापवाद सूत्रे बलीयसी भवतः। अंतरंगसूत्रापेक्षया अपवाद सूत्रं बलीयः भवति। उदाह्रियते पूर्वसूत्रापेक्षया परसूत्रं विप्रतिषेधे परं कार्यम् इति सूत्रबलात् बलवद् भवति। यथा वृक्षेभ्यः इत्यत्र वृक्षभ्यस् इत्यस्याम् अवस्थायां सुपि च इति सूत्रेण ययादौ सुपि भ्यस् परे अजन्ताङ्गस्य वृक्षस्य दीर्घप्राप्तिर्वर्तते। तथा च बहुवचने झल्येत् इति सूत्रेण झलादौ बहुवचने सुपि भ्यसि परे अजन्ताङ्गस्य वृक्षस्य एत्वा प्राप्तिर्भवति। किन्तु पूर्वसूत्रं सुपि च इति बाधित्वा परसूत्रं बहुवचने झल्येत् इति एतत् सूत्रं प्रवर्तते। परसूत्रापेक्षया नित्यसूत्रं बलवद् भवति। यथा तुदति तुद् ति इत्यस्यां दशायां पुगन्तलघूपधस्य च इति सूत्रेण सार्वधातुकसंज्ञके ति प्रत्यये परे लघूपधा अंगस्य तुदः तुद् इत्यस्य लघूपधगुणप्राप्तिः। तथा च तुदादिभ्यः शः इति सूत्रेण तुद् धातोः परः श विकरणस्य प्राप्तिः। किन्तु पूर्वसूत्रं पुगन्तलघूपधस्य च इति बाधित्वा नित्यसूत्रत्वेन तुदादिभ्यः शः इत्यनेन श विकरणं क्रियते। तुदादिभ्यः शः इति सूत्रस्य कृताकृतप्रसङ्गित्वेन नित्यत्वं सिद्ध्यति। उभय अस् अत्र जसि परे अयजादेशस्य स्थानिवद्भावेन उभयशब्दस्य तयप्रत्ययान्तत्वं वर्तते। एवञ्च पुगन्तलघूपधस्य च इति सूत्रं बाधित्वा नित्यं तुदादिभ्यः शः इति सूत्रं प्रवर्तते। किं नाम नित्यसूत्रम् इत्यत्र उच्यते कृताकृतप्रसङ्गी यो विधिः स नित्यः। परसूत्रापेक्षया अन्तरङ्गसूत्रं बलवद् भवति। तद्यथा उभये देवमनुष्याः इत्यत्र उभय अस् अस्यां परिस्थितौ प्रथमचरमतयाल्पार्धकतिपयनेमाश्च इति सूत्रेण जसि परे उभयशब्दस्य विकल्पेन सर्वनामसंज्ञा प्राप्ता भवति। किन्तु तां बाधित्वा सर्वादीनि सर्वनामानि इत्येतेन नित्यमेव सर्वनामसंज्ञा भवति। तस्याः विभक्तिनिरपेक्षत्वेन अन्तरङ्गत्वात् बह्वापेक्षत्वं बहिरङ्गत्वम् अल्पापेक्षत्वम् अन्तरङ्गत्वम् इति उच्यते। परसूत्रस्य अपेक्षया अपवादसूत्रं बलवद् भवति। यथा दध्ना इत्यत्र दधि टा अस्याम् अवस्थायाम् अस्ति दधि सक्थि अक्षणाम् अनुङ् उदात्तः इति सूत्रेण आ इति अजादौ विभक्तौ परे दधिशब्दस्य प्राप्तः अनङ्गादेशः परम् अनेकाल्शित् सर्वस्य परिभाषासूत्रमिदं बाधित्वा ङिच्च इति अपवाद परिभाषासूत्रस्य सहायतया अन्त्यस्य अलः इकारस्य स्थाने एव भवति। एवं नित्यापेक्षया अन्तरङ्गसूत्रं बलवद् भवति। यथा ग्रामणिनि कुले इत्यत्र ग्रामणि औ इत्यस्यां दशायां कृताकृतप्रसङ्गित्वाद् नित्यम् इको चि विभक्तौ इति सूत्रं तेन सूत्रेण प्राप्तं नुम् प्रथमतः कृते नुमि अनजन्तत्वाद् ह्रस्वो न संभवति। अन्तरङ्गसूत्रापेक्षया अपवादसूत्रं बलवद् भवति। तद्यथा दैत्यारिश्रीशः इत्यादौ दैत्य अरिः श्री ईशः अस्यां दशायाम् अकस्सवर्णे दीर्घः इति सूत्रं प्राप्तं। परं सवर्णदीर्घं बाधित्वा दैत्य अरि इत्यत्र अन्तरङ्गसूत्रेण आद्गुणः इत्यनेन गुणे प्राप्ते
तथा च श्रीशः इत्यत्र अन्तरङ्गसूत्रेण इको यणचि इत्यनेन यणि प्राप्ते तद्बाधित्वा उभयत्र अपवादत्वाद् कस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः क्रियते। तत्र वृत्तौ असिद्धं बहिरङ्गम् अन्तरङ्गे इत्यपि वाक्यं चर्चितं वर्तते। तस्य अर्थः भवति अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गकार्यम् असिद्धं भवति। उदाह्रियते शिवे हि इत्यत्र शिव आ आङ् उपसर्गः एवञ्च इहि इत्यत्र इण् धातुः लोट्लकारः। अस्यां दशायां शिव आ इत्यत्र अकस्सवर्णे दीर्घः इति सूत्रेण अ आ इत्यनयोः स्थाने सवर्णदीर्घः एकादेशः तथा आ इहि इत्यत्र आद्गुणः सूत्रेण आ इ इत्यनयोः स्थाने गुणः एकादेशः उभयोः युगपत् प्राप्तिर्भवति। परन्तु धातूपसर्गकार्यस्य अन्तरङ्गत्वात् आद्गुणः इति सूत्रेण आ इ इत्यनयोः स्थाने प्राप्तम् अन्तरङ्गकार्यं गुण एकादेशः धातूपसर्गकार्यभिन्नत्वेन बहिरङ्गकार्यं सवर्णदीर्घ एकादेशं बाधित्वा प्रथमान्तत्वाद् अन्तरङ्गकार्यं गुण एकादेशो भवति। धातूपसर्गयोः कार्यम् अन्तरङ्गं तद्भिन्नं बहिरङ्गम् इति उक्तं वर्तते। पुनश्च अकृतव्यूहाः पाणिनीयाः इत्यपि वाक्यं चर्चनीयं भवति। न कृतः अकृतः व्यूहः प्रकृतिप्रत्ययविवेचनं यैः ते अकृतव्यूहाः ते के इति चेत् ते पाणिनिशिष्याः। निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति इति अर्थः। उदाह्रियते सेदुषः सेद् वस् क्वसु अस् शस् इत्यस्यां दशायां वसः वकारस्य मत्वा वसः वकारं मत्वा भविष्यमाणः इट् आगमः अन्तरङ्गः सन्नपि प्रवृत्तो न भवति। कारणञ्च अत्र इडागमानन्तरं निमित्तस्य वकारस्य सम्प्रसारणद्वारा नाशः सुनिश्चितः वर्तते। तस्मात् प्रक्षालनाधिपङ्गस्य दूरादस्पर्शनं वरम् इति अनुरोधेन पाणिनिशिष्याः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति। इत्थम् अस्माभिः अस्मिन् पाठे काश्चन स्वयं पाणिनिना सूत्रिताः परिभाषाः अधीताः। तत्रापि अलोन्त्यस्य अनेकाल्शित्सर्वस्य ङिच्च इत्यत्र सर्वाः अपि परिभाषाः मनसि आकलय्य कथं विवेकः कर्तव्यः इति चिन्तितं। तदतिरिच्य महाभाष्यादिषु लिखितानि परिभाषारूपाणि वाक्यानि अपि कानिचन वाक्यानि अस्माभिः अत्र चर्चायां स्वीकृतानि। तत्र पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषायां सूत्रेषु विधानसन्दर्भे कथं तारतम्यं चिन्तनीयं भवति इति विचारितम्। एवञ्च अन्याः अपि अकृतव्यूहाः पाणिनीयाः असिद्धं बहिरङ्गम् अन्तरङ्गे इत्यादीनि वाक्यानि अस्माभिः अस्मिन् पाठे विमृष्टानि। धन्यवादः।